मंगला काले भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। श्री विश्वनाथो विजयते तराम। अद्य पुनः अस्य समूहस्य ये संस्थापकाः परम पूज्याः गुरुकल्पाः प्रोफेसर मदन मोहन झा महाभागाः तेषां पुनः धन्यवादं सविज्ञाय एवं चात्र ये समुपस्थिताः ये समुपस्थिताः सन्ति तेषां समेषाम् अत्र अत्यंत सौभाग्यस्य विषयः यत् मम परम पूज्याः गुरुवः अत एव अहं गुरुवन्दनं करोमि प्रतिदिनं। मम पूज्याः परम गुरवः नाम रामनारायण द्विवेदी गुरवः अत्र समुपस्थिताः सन्ति। तेषां चरणयोः प्रणमाञ्जलिं विनिवेदयामि। तेषां सदैव आशीर्वादः स्यात् इति कामनां करोमि। तत्र मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरण सिद्धान्त कौमुदीयं विरच्यते इति तत्र मंगलाचरणोपरि विचारः प्रचलति। वैयाकरण सिद्धान्त कौमुद्याः अध्यापनाय अहं समुपस्थितोऽस्मि। तत्र मंगलाचरणे विचारः प्रचलति। तत्रापि मंगलाचरणे मुनित्रयं नमस्कृत्य इत्यत्र विचारः प्रचलति। तत्र मुनित्रयम् इत्यत्र द्वितीया विभक्ति वर्तते इति तत्र द्वितीया कुत्र केन सूत्रेण भवति तर्हि कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्तिः भवति। तत्र किं नाम कर्मत्वम् इति चेत् कर्तुरिप्सितमम् इति सूत्रेण कर्मसंज्ञा भवति। अनन्तरं च कर्मणि द्वितीया इति सूत्रेण द्वितीया भवति। तत्र कर्मणि द्वितीया इति सूत्रस्य को अर्थः इति चेत् प्रथमं ह्यः मया उक्तः तस्यार्थः कः इति चेत् प्रकृद्धातुपात् प्रधानीभूत व्यापाराश्रयाभिन्नाश्रय वृत्तियो व्यापारः तादृश व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा तादृश इच्छा निरूपित विषयता विशिष्टाभिन्नं कारकं कर्मसंज्ञकं भवतु इति सूत्रस्य सामान्यार्थः इति सूत्रस्य अर्थः भवति। तत्र वैशिष्ट्यं च स्ववाचक धातु वाच्यत्व स्वप्रयोज्यत्वे तदुभय संबंधेन तथा च संघटनं करोमि। यथा मुनित्रयं नमस्कृत्य इत्यत्रैव पश्यन्तु। प्रकृद्धातुः का मुनि नमस्कृत्य इत्यत्र नमः पूर्वक क्री धातुः वर्तते। प्रकृद्धातुः पात्र प्रधानीभूतः व्यापारः नमस्कार रूपः अर्थात स्वापेक्ष स्वावधिक उत्कर्ष बोधनानुकूलो व्यापारः अर्थात करशिर संयोगादि रूपः व्यापारः अत्र प्रकृद्धातुः पात्र प्रधानीभूतः व्यापारः अथवा नमः पद प्रयोग रूपः व्यापारः अत्र स्वीकर्तव्यः। तर्हि अत्र नमः पद प्रयोग रूपः व्यापारः अथवा करशिर संयोगादि रूपः व्यापारः अत्र प्रकृद्धातुः पात्र प्रधानीभूतो व्यापारः। तत्र धात्वर्थः कः इति चेत् नमः पूर्वक क्री धात्वर्थः कः इति चेत् तत्र मया उक्तं पूर्वमेव प्रतिपादितं वर्तते। तत्र स्वावधिक उत्कर्ष अपकृष्टत्व प्रकारक बोध प्रकारक बोधानुकूलो व्यापारः अथवा स्वावधिक उत्कर्ष बोधनानुकूलो व्यापारः इति क्रीधात् नमः पूर्वक क्रीधात्वर्थः नमस्कारः तदेव नमस्कार पदेनापि उच्यते। अतः अत्र प्रकृद्धातुः पात्र प्रधानीभूतः व्यापारः कः कर्तुरीप्सितम् इति सूत्रस्य अर्थस्य संघटनं करोमि। तत्र प्रकृद्धातुः पात्र प्रकृद्धातुः कः इति चेत् नमः पूर्वक क्री धातुः वर्तते। प्रकृद्धातुः पात्र प्रधानीभूतः व्यापारः कः इति चेत् करशिर संयोगादि रूपः व्यापारः अथवा नमः पद प्रयोगादि रूपः व्यापारः अत्र ग्राह्यः।
तर्हि तादृश व्यापाराश्रयः कः भट्टोचितः कर्ता वर्तते यतोहि व्यापार प्रकृद्धातुपात् प्रधानीभूत व्यापाराश्रयत्वमेव कर्तृत्वं भवति अतः प्रकृद्धातुपात् प्रधानीभूत व्यापाराश्रयः कः कर्ता अत्र भट्टोचितः वर्तते कथं वर्तते इति अग्रे तस्योपरि अपि विचारः भविष्यति अतः प्रकृद्धातुपात् प्रधानीभूतः व्यापारः व्यापारः कर्षि संयोगादिरूपः व्यापारः तस्याश्रयः भट्टोजिदीक्षितः कर्ता तादृश आश्रयाभिन्न आश्रयः कः तदेव भट्टोचितः एव तदवृत्ति व्यापारः कर्षि संयोगादिरूपः व्यापारः तादृश व्यापार विशिष्टं फलम् स्वावधिक उत्कर्ष बोधः स्वावधिक उत्कर्ष बोधः स्वावधिक उत्कर्ष बोध रूपं फलं वर्तते अतः व्यापार विशिष्टं फल कर्षि संयोगादि रूपः यः व्यापारः तादृश व्यापार विशिष्टं फलं स्वावधिक उत्कर्ष बोध रूपं फलं तादृश कथं वैशिष्ट्यं च केन संबंधेन स्वप्रयोज्यत्व स्ववाचक धातुवाच्यत्व तत्र पश्यन्तु स्व नमः पूर्वक क्रीधा व्यापारः कर्षि संयोगादि रूपः व्यापारः तदवाचक धातुः नमः पूर्वक क्री धातुः तदवाच्यत्वं फले अस्ति नास्ति वा अस्ति कर्षि स्वावधिक उत्कर्ष बोध रूपे फले एतद् वर्तते अतः व्यापार विशिष्टं फलम् एक संबंधेन जातं किं स्वावधिक उत्कर्ष बोध रूपं फलं द्वितीयस्य संबंधः वर्तते स्वप्रयोज्यत्वम् अतः व्यापारजन्यमेव फलं भवति प्रयोज्यत्वं नाम जन्यजन्यत्वं जन्यत्वान्यतरत्वं प्रयोज्यत्वं जन्यत्वमपि भवति जन्यजन्यान्यतरत्वं जन्यत्वं जन्यजन्यान्यतरत्वं प्रयोज्यत्वम् इति प्रयोज्यत्वस्य लक्षणं शास्त्रेषु लिखितं वर्तते अतः तत्र व्यापार प्रयोज्यं फलमस्ति बोधरूपं फलमस्त्येव अतः स्ववाचक धातुवाच्यत्वमपि कुत्र वर्तते बोधरूपे फले वर्तते अपि च स्वप्रयोज्यत्व रूपमपि रूपः अपि सम्बन्धः बोधरूप स्वावधिक उत्कर्ष बोधरूपे फले वर्तते अतः उभय संबंधेन व्यापार विशिष्टं फलं बोधरूपं फलं जातं तादृश फलाश्रय तादृश तत्र फलाश्रयत्व प्रकारिका इच्छा का वर्तते एते मुनित्रयः तादृश बोधरूप फलाश्रयः भवन्तु इत्याकारिका इच्छा भट्टो इच्छितस्य वर्तते भट्टो इच्छित वृत्तिः वर्तते यतोहि इच्छा कस्य ग्राह्या तत्र कर्तृवृत्तिरिच्छारेव ग्राह्या तर्हि तत्र भट्टो इच्छित इच्छा का वर्तते एते मुनित्रयः किं भवन्तु बोधरूप स्वावधिक उत्कर्ष रूप बोध फलाश्रया भवन्तु बोधरूप फलाश्रया भवन्तु तर्हि तत्र बोधरूपं यत् किमस्ति फलाश्रयत्वं तत्र प्रकारीभूतः वर्तते फलाश्रयश्च विशेषभूतः वर्तते अतः फलाश्रयत्व प्रकारिका इच्छा वर्तते इयम् इच्छा भट्टो इच्छित वृत्ति या इच्छा सा इच्छा जाता संजाता तत्र तादृशा निरूपित उद्देश्यताश्रय तादृशिक्षीयोद्देश्यं किं वर्तते मुनित्रयं वर्तते तादृशिक्षीयोद्देश्यताश्रया भिन्नं कारकमपि मुनित्रयं वर्तते क्रियाजनकत्वात् तस्मात् मुनित्रय इति भवति मुनित्रयस्य भवति कर्म संज्ञा मुनित्रय भवति कर्म अतः कर्मणि द्वितीय इति सूत्रेण तत्र भवति कर्म द्वितीया विभक्ति मुनित्रय तत्र ह्यः विचारः जातः कि किमर्थं तत्र द्वितीया विभक्तिः श्याम बिहारी महोदयाः सन्ति तेषामपि अत्यन्तं स्वागतं करोमि यतोहि ते अतीव विद्वांसः सन्ति वेदान्तस्य निष्णाताः सन्ति वेदान्तविषये अतः तेषामपि अत्यन्तं स्वागतं करोमि तत्र हार्देन स्वागतं व्याहरामि तत्र मुनित्रयं नमस्कृत्य इत्यत्र मया उक्तं किमस्ति वहाँ मुनित्रयं में नमः पद प्रयोग है इसलिए चतुर्थी विभक्ति भी प्राप्त है और द्वितीया विभक्ति भी प्राप्त है कर्म होने के कारण अब द्वितीया विभक्ति ही क्यों होती है चतुर्थी विभक्ति क्यों नहीं होती ये जिज्ञासा थी तो बताया गया था कि उपविभक्तेः कारक विभक्तिर बलियसी इति न्यायेन यह अंतरंग मूलकः यह न्यायः वर्तते तेन न्यायेन कारक विभक्तेः बलवत्वात् किं भवति द्वितीया विभक्ति भवति किं न भवति चतुर्थी विभक्ति न भवति यतोहि चतुर्थी विभक्ति उपविभक्तिः वर्तते तत्र उपविभक्तेः किं लक्षणम् इति चेत् उक्तं मया
क्रियाकारक भाव संबंधेतर संबंध प्रतिपादिका विभक्ति उपविभक्ति अथवा विशेष पदाश्रयत्वेन विहित विभक्ति या विहित विभक्ति भवति सा विभक्ति उपविभक्ति पदेन उच्यते। अपि च कानां कारक विभक्ति इति चेदुक्तं क्रियाकारक भाव संबंध प्रतिपादिका विभक्ति कारक विभक्ति तत्र अथवा क्रिया जनकत्व मात्रार्थक क्रिया जनकत्वार्थ प्रतिपादिका विभक्ति कारक विभक्ति अथवा क्रिया तत्र यदि क्रिया जनकत्वार्थ प्रतिपादिका विभक्ति कारक विभक्ति इति उच्यते चेत् किं भवति? मातुः स्मरति इत्यत्रापि क्रिया जनक माता किमस्ति स्मरण क्रियायाः जनिका वर्तते माता इति। तस्मात् क्रिया जनकत्व रूपार्थ प्रतिपादिका विभक्ति मातुः स्मरति इत्यत्र शेषे षष्ठी इति सूत्रेण विधीयमाना या षष्ठी वर्तते तत्रापि वर्तते। अतः षष्ठी अपि किं भविष्यति? कारक विभक्ति पदेन तस्यापि व्यवहारः भविष्यति, व्यवहारापत्तिः। अतः किमस्ति? कारक विभक्ति का नाम कारक विभक्ति तस्मात् तत्र अतिव्याप्तिः भविष्यति। उपविभक्तौ अपि एतत् लक्षणं गमिष्यति चेत् कारक विभक्ति लक्षणे अतिव्याप्तिरूप दोषः भवति। तस्मात् लक्षणमेव न संभवति। यतोहि लक्षणत्वं नाम दोषत्रय शून्यत्वं लक्षणत्वं। तस्मात् तत्र दोषत्रय शून्यता न भविष्यति अतिव्याप्ति दोषसतत्वात्। तस्मात् का नाम कारक विभक्तिः इति चेत् तत्र उक्तं वर्तते शास्त्रेषु बहुधा किं क्रियाजनकत्व मात्रार्थक विभक्तिः कारक विभक्तिः अथवा क्रियाजनकत्वेन विवक्षितो अर्थः कारक विभक्ति पदेन उच्यते। तर्हि षष्ठी विभक्तेः क्रियाजनकत्वेन विवक्षितत्वं नास्ति। अतः षष्ठी विभक्तिः कारक विभक्तिः नास्ति। तस्मात् अत्रापि चतुर्थी विभक्तिः कारक विभक्तिर्नास्ति। यत् उपविभक्तिः वर्तते यतोहि क्रियाजनकत्वेन तस्य विवक्षा नास्ति। तस्मात् क्रियाजनकत्वेन विवक्षिता या विभक्ति भवति अथवा क्रियाजनकत्वेन विवक्षितः यः अर्थः सैव किं भवति? कारक विभक्तित्वेन पदेन उच्यते। तस्मात् तत्र या चतुर्थी विभक्ति वर्तते सा क्रियाजनिका नास्ति। तस्मात् किं भवति? कारक विभक्तिः न भवति। अथवा क्रियाकारक भाव संबंधेतर संबंध प्रतिपादिका वर्तते यतोहि क्रियाकारक भावेतर संबंधः वर्तते उद्देश्य विधेय भावः संबंधः तादृश संबंध प्रतिपादिका यं चतुर्थी विभक्तिः वर्तते। तस्मात् यं चतुर्थी विभक्तिः कारक उपविभक्तिः वर्तते। द्वितीया विभक्तिश्च क्रियाकारक भाव यतोहि मया उक्तं तत्र विभक्तीनां कारक विभक्तीनां तत्र अर्थद्वयः भवति। कर्मत्वाद्यर्थापि भवन्ति अपि च क्रियाजनकत्वमपि अर्थः भवति। तस्मात् क्रियाजनकत्वमपि क्रियाकारक भाव संबंधः अपि भवति अर्थः। अतः क्रियाकारक भाव संबंधार्थ प्रतिपादिका कर्म क्रिया भाव संबंध प्रतिपादिका यं द्वितीया विभक्तिः वर्तते। तस्मात् यं द्वितीया विभक्तिः कारक विभक्तिः अपि च चतुर्थी विभक्तिः उपविभक्तिः इति धिया उपविभक्तेः कारकतिर्बलियसि इति धिया तत्र किं भवति? चतुर्थी विभक्ति न भवति, तत्र द्वितीया विभक्तिरेव भवति। अपि च किं भवति? कारक विभक्तिः नियमः वर्तते यत्र काचित् क्रिया न दृश्यते तत्र असभू क्रियति आक्षिप्यते। अस्तिर्भवन्ति परो अप्रयुज्यमानोऽप्यस्ति इति भाष्ये च उक्तम्। अतः किमस्ति? तेन किं भवति? यत्र काचित् क्रिया न भवति तत्र असभू क्रियति आक्षिप्यते इति सामान्यः नियमः। तथा च सर्वत्र यतोहि सर्वं वाक्यं क्रियायां परिसमाप्यते तस्मात् सर्वत्रैव क्रियायाः क्रियावाचकस्य पदस्य अध्यारः भवति। तस्मात् मुनित्रयं नमस्कृत्य इत्यत्र तु क्रियावाचकं पदमस्त्येव। तत्र क्रियावाचक पदं किं भवति? प्रधानीभूतं भवति। क्रिया तत्र प्रधानीभूता भवति। तन्निमित्तिका कारक विभक्ति भवति। अतः कारक विभक्तिः किं भवति? प्रधानीभूता भवति, बलवती भवति। यतोहि प्रधानीभूत क्रिया निमित्तिका भवति कारक विभक्तिः, अतएव कारक विभक्तिः प्रधानीभूता भवति। प्रधानीभूता भवति, प्रधान कार्यं सर्वतो बलवत् इति धिया तत्र किं भवति? कारक विभक्तिः एव भवति, न तु उपविभक्तिः।
क्रियाकारक भावः सम्बन्धश्च सर्वत्रैव भवति। अतएव अयं न्यायः क्रियाकारक भाव मूलकः अयं न्यायः वर्तते। तत्र किमस्ति उपद्व्य अन्यः तत्र संसारेषु दृश्यते, लोके दृश्यते यत् किमस्ति बहवः सम्बन्धाः भवन्ति, बहु सम्बन्धाः भवन्ति, किन्तु सर्वेपि सम्बन्धाः क्रियाकारक भाव मूलकाः भवन्ति। यथा पश्यतु राज्ञः पुरुषः इत्यत्र स्वस्वामी भावः सम्बन्धः वर्तते, तत्रापि क्रियाकारक भावः सम्बन्धः अस्ति। यदि क्रियाकारक भावः सम्बन्धः न स्यात् तर्हि स्वस्वामी भाव सम्बन्धः एव नैव भवितुम् अर्हति। यतोहि तत्र राजा ददाति, पुरुषं गृह्णाति, अतएव राजा स्वामी वर्तते, पुरुषे स्वत्वं वर्तते। यदि राजा न ददाति, पुरुषं न गृह्णाति, तर्हि राजा कथं स्वामी भवितुम् अर्हति। अतः तत्रापि क्रियाकारक भावः सम्बन्धः वर्तते। सर्वत्रैव क्रियाकारक भावः सम्बन्धः भवति। अतः क्रियाकारक मूलकः अन्ये सम्बन्धाः भवन्ति, मूलकाः भवन्ति। तस्मात् किमस्ति क्रियाकारक भावः सम्बन्धः अन्तरङ्गः भवति। अतः तादृशसम्बन्धम् आश्रित्य तत्र षष्ठी तत्र कार्यविभक्तिः भवति, उपविभक्तयः न भवन्ति, तेषां दुर्बलत्वात् बहिरङ्गत्वात्। अतः अत्रापि किं जातं, कारक विभक्ति इत्युक्ते द्वितीया विभक्तिरेव भवति, चतुर्थी विभक्ति न भवति। अनेन न्यायेन उपविभक्तेः कारक विभक्तिर्बलीयसी इति धिया तत्र किं भवति, द्वितीया विभक्तिरेव भवति, चतुर्थी न भवति। पुनः एका आशंका उदेति, भो अत्र चतुर्थी विभक्ति प्राप्ता अस्ति नास्ति वा? अत्र चतुर्थी विभक्ति प्राप्ता एव नास्ति, अतः कथम् अनेन न्यायेन तस्य वारणं क्रियते? सा तु स्वतः एव व्यावृत्ता वर्तते। चतुर्थी विभक्ति स्वतः एव व्यावृत्ता वर्तते, कथं तस्य वारणं क्रियते? तर्हि पृच्छति, कथं तस्य स्वतः व्यावृत्ति वर्तते, कथं तस्य स्वतः प्राप्तिर्नास्ति इति चेत् वदामि, नमस्कृत्य इत्यत्र समासवृत्तिः वर्तते। नमस्कृत्य इत्यत्र समासवृत्तिः वर्तते। समासे खलु भिन्नैव शक्तिः पंकज शब्दवत् इति धिया समासे किं भवति, जहस्वार्थावृत्तिः अजहस्वार्थावृत्तिरिति वृत्तिद्वयं भवति। तत्र जहस्वार्थावृत्तिः वर्तते। अतः किमस्ति, जहत्स्वार्था कानां जहस्वार्थावृत्तिः इति चेत् तस्य विग्रहः, तस्य अर्थस्य कः इति चेत् तत्र ग्रन्थेषु लिखितं वर्तते यत् जहति पदानि स्वार्थं यस्यां वृत्तौ सा वृत्तिः जहस्वार्था वृत्तिः। जहति पदानि स्वार्थं यस्यां वृत्तौ सा वृत्तिः जहस्वार्था वृत्तिः पदेन उच्यते। तर्हि अत्र किमस्ति, अर्थात् यस्यां वृत्तौ पदानि किं भवन्ति, स्वार्थं जहति, पदानाम् अर्थः न भवति, त्यागं कुर्वन्ति, सा वृत्तिः किं भवति, जहस्वार्था वृत्तिः भवति। अतः अत्र किमस्ति, मुनित्रयम् इत्यत्र मुनिपदं स्वार्थं जहति इति धिया तत्र समुदायार्थः भवति, तत्र अवयवार्थः न भवति। तत्र अवयवार्थः न भवति। यथा कृष्णसर्पः इत्यादि स्थलेषु तत्र अवयवार्थः न प्रतीयते, मण्डपः इत्यादि शब्देषु च किं भवति, तत्र अवयवार्थः न भवति, तत्र समुदायार्थः भवति। अतः अत्रापि अवयवार्थः न भवति, नमः पदस्य अर्थः एव न भवति। तस्मात् नमः पद किं भवति, अनर्थकः भवति। नमः स्वस्ति स्वाहा सुधालम्बसंयोगाच्च इत्यत्र नमः इत्यत्र परिभाषा प्रवर्तते अर्थवत् ग्रहणे नानर्थकस्य इति। अर्थवत् ग्रहणे नानर्थकस्य इति। यथा प्रादुहोढोढे शिष्येषु इत्यत्र किमस्ति, ऊढग्रहणेन अर्थवदेव ऊढ गृह्यते, न तु अक्तवन्तस्य एकदेशस्य तत्र ऊढ गृह्यते, तेन प्रौढवान् इत्यत्र यथा वृद्धिः न भवति, तद्वदेव अत्रापि नमः पदेन कीदृशः नमः शब्दः गृह्यते इति चेत् अर्थवान्
अर्थवत् विशिष्टः यः नमः शब्दः भवति तस्यैव ग्रहणं क्रियते। मुनित्रयं नमस्कृत्य इत्यत्र यः नमः शब्दः वर्तते सार्थवान् नास्ति। यतोहि समासः वर्तते नमस्कृत्य इत्यत्र, समासे नमः जः स्वार्थावृत्तिः भवति, जः स्वार्थावृत्तेः सत्त्वात् नमः शब्दः तत्र निरर्थकः वर्तते, अर्थवत् विशिष्टः नास्ति। तस्मात् तस्य योगे किं न भवति, तत्र नमः शब्द तत्र अर्थवत् विशिष्ट नमः शब्दस्य अभावात् नमः स्वस्ति स्वाहा स्वधारं वसुति योगाच्चेति सूत्रेण चतुर्थी प्राप्ता एव नास्ति, अर्थवत् विशिष्ट नमः शब्दस्य अभावात्। तस्मात् कथं वारणं क्रियते भो? उपद्व्यक्ते कार्ययुक्तिर्वलीयसे इत्यनेन कथं वारणं क्रियते? यतोहि प्राप्तौ सत्यामेव तत् वारणं करणीयं, प्राप्तिरेव नास्ति, तस्मात् कथं वारणं क्रियते? यद्यपि एषः पक्षः बालमनोरमा तत्त्वबोधिन्यामपि किञ्चित् उक्तं वर्तते, तस्य अयमेव अभिप्रायः। तस्मात् कथं तत्र चतुर्थी विभक्ति प्राप्ता इति चेदुच्यते नास्ति भो, जः स्वार्थावृत्तिः सर्वत्र न भवति इति पूर्वमपि प्रतिपादितं वर्तते मया मुनित्रय इति पदार्थ विवेचन प्रसंगे। जः स्वार्थावृत्तिः सर्वत्र न भवति, जः स्वार्थात् तत्रैव रूढिर्यत्र विरोधनी, जः स्वार्थात् तत्रैव रूढिर्यत्र विरोधिनी इति धिया सर्वत्र जः स्वार्थावृत्तिः न भवति, जः स्वार्थावृत्तिः तत्रैव भवति यत्र रूढ्यर्थेन सह अवयवस्य विरोधः भवति, अवयवार्थस्य विरोधः भवति, तत्रैव किं भवति, जः स्वार्थावृत्तिः भवति। यत्र अवयवार्थ विरुद्धो समुदायार्थः तत्रैव स इति तदर्थः। अतः यत्र किमस्ति जः स्वार्थावृत्ति, अत्र तथा नास्ति भो। अतः अत्र जः स्वार्थावृत्तिः नास्ति। कृष्णसर्पः इत्यादि स्थले तु वर्तते, यतोहि तत्र समुदायार्थः भिन्नः, अवयवार्थस्य तत्र भिन्नः भवति, अतः तत्र जः स्वार्थावृत्तिः भवति, किन्तु अत्र तथा नास्ति, अतः अत्र जः स्वार्थावृत्तिः नास्ति। मुनित्रय यहाँ पर जहाँ स्वार्थावृत्ति नहीं है, जिससे क्या है, नमः शब्द अर्थवान है, अतः अर्थवत्व विशिष्ट नमः शब्द से सत्वात् अत्र चतुर्थी विभक्ति प्राप्ता वर्तते। कथं न भवति, उपरिव्यक्ते कारक विभक्तिर्वलीयसी इति न्यायेन वारणं भवति। पुनः जिज्ञासा भवति नास्ति भो, उपरिव्यक्तेः कारक विभक्तिर्वलीयसी अनेन न्यायेन किं भवति? अनेन न्यायेन किं भवति? इस न्याय के द्वारा होता क्या है? तो कहा कि इस न्याय के द्वारा भैया यत्र एकस्मिन् लक्ष्ये किमस्ति, यत्र एकस्मिन् लक्ष्ये द्वयोः विभक्त्योः प्राप्तौ किं भवति, विरोधे च सति कारक विभक्तेः बलवत्वबोधनद्वारा तत्तत् लक्ष्यस्थ तत्तत् कारक विभक्तीनां साधुत्वं बोध्यते, व्यवस्थाप्यते अनया परिभाषया। अर्थात जहां पर एक लक्ष्य में दो विभक्तियां एक साथ प्राप्त हो, कारक विभक्ति भी प्राप्त हो और उपपद विभक्ति भी प्राप्त हो एक साथ, वहां विरोध होने पर क्या होता है, ये न्याय कारक विभक्ति में बलवत्व बोधित करती है और फिर कारक विभक्ति का साधुत्व बोध, लक्ष्य में जो प्रवृत्त कारक विभक्ति है, कृत जो कारक विभक्ति है, उसका साधुत्व बोधित करती है। किंतु यहां ऐसा नहीं, मुनित्रयम् नमस्कृत्य यहां ऐसा नहीं। क्यों? क्योंकि मुनित्रयम् नमस्कृत्य यहां देखिए चतुर्थी विभक्ति कब प्राप्त है, चतुर्थी नमः स्वस्ति स्वाहा स्वधा इस सूत्र से चतुर्थी विभक्ति कब प्राप्त है, जब नमः मुनित्रय पदार्थ का नमः पदार्थ में अन्वय करते हैं, तब क्या प्राप्त है, द्वितीया विभक्ति प्राप्त है। और जब मुनित्रय का नमस्कार पदार्थ में नमः पूर्वक क्री धात्वर्थ जो फल है, बोध रूप फल है, स्वावधिक उत्कर्ष बोध रूप जो फल है, उसमें जब अन्वय करते हैं तब क्या होता है, द्वितीय विभक्ति प्राप्त होती है। इसलिए
एक समय में एकस्मिन् समये किं नास्ति युगपत् प्राप्तिः नास्ति उभयोः। अतः अत्र विरोधः एव नास्ति। तस्मात् कथम अनेन बलवत्वं बोध्यते भो? इस परिभाषा के द्वारा कैसे बलवत्व बोधित कर रहे हैं? तो कहा भैया एवं नास्ति। नमः मुनित्रय का नमः पदार्थ में अन्वय विवक्षा में क्या होती है? चतुर्थी विभक्ति प्राप्त है। और नमः पूर्वक कृ धात्वर्थ जो फल है, बोध रूप फल है, उसमें अन्वय विवक्षा करने पर क्या प्राप्त है? द्वितीय विभक्ति प्राप्त है। अतः दोनों की युगपत प्राप्ति नहीं है। अतः कथम बार्यते? तो वक्तव्यम नास्ति भो, युगपत प्राप्ति वर्तते, युगपत प्राप्ति वर्तते। तर्हि वदति कश्चित् भो यदि युगपत प्राप्ति वर्तते तर्हि वक्तव्यम, तर्हि वक्तव्यम, तर्हि वक्तव्यम कथम अत्र युगपत प्राप्ति वर्तते? कथम अत्र युगपत प्राप्ति नास्ति, युगपत प्राप्ति वर्तते इति चेत् तत्र उच्यते। तत्र किमस्ति पश्यन्तु, तत्र एकः नियमः वर्तते। द्योतकवाचक पदसंविभ्यारे विषयता उभय पद प्रयोज्या भवति। द्योतक वाचक पदसंविभ्यारे विषयता उभय पद प्रयोज्य। अत्र नमः इति निपात वर्तते, क्री इति धातु वर्तते, अतः निपातानां द्योतकत्वं स्वीकृतं। तस्मात् नमः इति द्योतक वर्तते, क्री इति वाचक वर्तते। अतः द्योतक वाचक पद संविभ्यारः वर्तते। अतः तत्र विषयता उभय पद प्रयोज्या भवति। या बोधिया विषयता भवति सा उभय पद प्रयोज्या भवति। तथा च अत्र पश्यन्तु, देखिए मुनित्रय नमस्कृत्य यानी क्री धात्वर्थ जो फल है, क्या फल है? बोध रूप फल बताए थे। स्वावधिक उत्कर्ष, उत्कर्ष रूप जो बोध है, स्वावधिकोत्कर्ष बोधनानुकूलो व्यापारः। तत्र स्वावधिकोत्कर्ष जो बोध है वही क्या है? फल है। और उसी फल में वो फलनिष्ठा जो बोधिया विषयता है, फलनिष्ठा जो बोधिया विषयता है, उसमें क्या है? उसी में अन्वय करने पर क्या प्राप्त है? द्वितीया भी प्राप्त है और चतुर्थी भी प्राप्त है। क्यों? क्योंकि नमः पद प्रयोज्या या विषयता, तन्निरूपिता या विषयता, तादृश विषयता प्रयोजकत्वेन तात्पर्य विषयीभूतात् प्रातिपदिकात् चतुर्थी विभक्ति भवतु इति नमः स्वस्ति स्वाहा इति स्वलालम् इति सूत्रस्य अर्थः वर्तते। अयेषा अर्थः च अवश्यमेव करणीयः इति मया पूर्वमेव प्रतिपादितं वर्तते। यदि न क्रियते तर्हि हरे काश्यां नमः इत्यत्र काशीपदेऽपि चतुर्थ्यापत्तिः। तस्मात् एषा अर्थः अवश्यमेव अभ्युपगन्तव्यः, स्वीकर्तव्यः। स्वीकारे च किं भवति? नमः पद प्रयोज्या या विषयता, सा नमः पद प्रयोज्या या विषयता विधेयत्वाख्या विषयता, सा च किन्निष्ठा? वही स्वावधिक उत्कर्ष बोध रूप बोध निष्ठा वर्तते। अतः तत्र यतो हि द्योतकवाचक पदसंविभ्यारे या विषयता भवति सा उभय पद प्रयोज्या भवति। सा च बोध रूपा फल निष्ठाया विषयता वर्तते, बोधिया विषयता, सा नमः पद प्रयोज्या भी वर्तते, अक्रि धातु पद प्रयोज्या वर्तते। अतः उभय पद प्रयोज्या वर्तते। तत्र अन्वय विवक्षायां द्वितीया भी प्राप्ता, चतुर्थी भी प्राप्ता। तत्र कथं न भवति चेत् उपविभक्तेः कारकविभक्तिर्बलीयसी, अनेन न्यायेन तस्य वारणं भवति। अतः एवं रीत्या उभय युगपत् प्राप्तिः प्रतिपादनीया, एवं च तस्य अनेन न्यायेन अतएव वारणं भवति इति शास्त्रेषु प्रपञ्चितं वर्तते, लिखितं वर्तते। पुनः अत्र जिज्ञासा भवति, भो मुनित्रयं नमस्कृत्य, मुनित्रयं नमस्कृत्य इत्यत्र किमस्ति? मुनित्रय कर्म वर्तते। नमस्कृत्य इत्यत्र इति कृदन्त तदादिः वर्तते। यदि अक्त्वा वर्तते, अक्त्वा स्थाने ल्यपः च संजातः वर्तते, अतः नमस्कृत्य इति कृदन्त वर्तते। एकं सूत्रं वर्तते, कर्ति कर्मणोः कृति, कर्ति कर्मणोः कृति।
अस्य सूत्रस्य अर्थः वर्तते। उदाहरणं किमस्ति? जगतः कर्ता कृष्णस्य कृतिः, जगतः कर्ता कृष्णस्य कृतिः इति उदाहरणं वर्तते अस्य सूत्रस्य। तर्हि कर्मणः उदाहरणं कर्मणः यद् उदाहरणं वर्तते तत्र विचारः क्रियते जगतः कर्ता इत्यत्र। पश्यतु, जगतः कर्ता इत्यत्र किमस्ति? कृदन्त तदादिकः वर्तते। अनेन अस्य सूत्रस्य अर्थः कः इति चेत् वदामि। कृदन्त तदादि योगे सति, कृदन्त तदादि योगे सति कृत प्रकृति उपस्थाप्य क्रिया निरूपितानुक्त कर्तृत्व कर्मत्ववदर्थवाचकात् प्रातिपदिकात् कर्तरि कर्मणि अर्थे षष्ठी भवतु इति सूत्रस्य अर्थः भवति। कृदन्त तदादि प्रयोगे सति कृत प्रकृति उपस्थाप्य क्रिया निरूपितानुक्त कर्तृत्व कर्मत्ववदर्थवाचकात् प्रातिपदिकात् कर्तरि कर्मणि अर्थे षष्ठी भवति इति सूत्रस्य अर्थः भवति। तथा च पश्यन्तु, जगतः कर्ता इत्यत्र किमस्ति? कृदन्त तदादिकः कर्ता इति। यतो हि कर्तृशब्दे किमस्ति? क्रिधातोः त्रिच् प्रत्ययः भवति, स्वाद् अनन्तरं च कर्ता इत्यस्य सिद्धिः भवति। तत्र कर्तृ इति किमस्ति? कृदन्त तदादिः वर्तते। अतः कृदन्त तदादि योगे सति, सहोच्चारणे सति किं भवति? कृत प्रकृति, कृत तत्र त्रिस् प्रत्ययः कृत वर्तते, कृत प्रत्यय प्रकृति का वर्तते, क्री धातु वर्तते, कृत प्रकृति उपस्थाप्या क्रिया का उत्पत्ति अनुकूलात्मिका क्रिया, कृत प्रकृति उपस्थाप्या क्रिया उत्पत्ति अनुकूलात्मिका क्रिया, तादृश क्रिया निरूपिता अनुक्त कर्मत्व विशिष्टार्थः जगत रूपः अर्थः तदर्थवाचक किमस्ति? जगत्। तस्मात् प्रातिपदिकात् भवति कर्मणि अर्थे षष्ठी। तस्मात् जगतः इति षष्ठ्यन्तं निष्पद्यते, यस्य अर्थः भवति जगत् कर्मकम्। यतो हि षष्ठ्यार्थः कर्म भवति, कर्मत्वं भवति। तस्मात् अत्र एतादृशः अर्थः भवति। अतः अत्रापि कर्ति कर्मणोः कृत् इति सूत्रेण मुनित्रयम् इत्यत्र षष्ठी प्राप्ता। कथं न भवति? यतो हि कथं प्राप्ता इति चेत् उच्यते अत्र कृदन्त तदादि मुनि नमस्कृत्य इत्यत्र मया उक्तं क्री धातुः किं भवति? अक्त्वा प्रत्ययः भवति, तदस्थाने ल्यपादेशः भवति। अतः नमस्कृत्य इति किमस्ति? कृदन्त तदादिः वर्तते। यद्यपि कृत्य इत्येव कृदन्त तदादिः वर्तते, तथापि कृतग्रहणे गतिकारपूर्वस्यापि ग्रहणम् इत्यादिना तत्र नमस्कृत्य इति किमस्ति? कृदन्त तदादिः वर्तते। अतः कृदन्त तदादि योगे सति कृत प्रकृति, कृत कः? अक्त्वा प्रत्ययः, कृत प्रत्यय प्रकृतिः कः? क्री धातुः, कृत प्रत्यय प्रकृति उपस्थाप्या क्रिया बोधानुकूलात्मिका क्रिया, तादृश क्रिया निरूपिता अनुक्त कर्मत्व विशिष्टः अर्थः कः? मुनित्रय रूपः अर्थः तदर्थवाचकं मुनित्रय इति। तस्मात् प्रातिपदिकात् मुनित्रय इति प्रातिपदिकात् षष्ठी प्राप्ता। कथं न भवति भो? अत्र षष्ठी प्राप्ता वर्तते, सा षष्ठी विभक्ति कथं न भवति? यहाँ पर षष्ठी विभक्ति कैसे नहीं होती? जैसे जगतः कर्ता यहाँ पर षष्ठी हुई है, उसी तरह से मुनित्रयम् नमस्कृत्य यहाँ षष्ठी क्यों नहीं होती? तो इसका उत्तर है कि नास्ति भो। अत्र षष्ठी विभक्ति यद्यपि प्राप्ता वर्तते इति सत्यं, किन्तु तस्याः निषेधः भवति। केन? न लोकाव्ययनिष्ठा खलृतॄणाम् इति एकं सूत्रं वर्तते, तेन सूत्रेण षष्ठ्याः निषेधः भवति। यतो हि कृतव्ययोगे षष्ठी न भवति, अतः अत्र षष्ठी न भवति। तस्मात् किं भवति? अत्र द्वितीया विभक्तिरेव भवति। पुनः अत्र अस्तु द्वितीया विभक्ति संजाता, षष्ठी विभक्ति नहीं भवति, चतुर्थीपि नहीं भवति, द्वितीया एव भवति। मुनित्रयम्, अतएव मुनित्रयम् इत्यत्र द्वितीया विभक्ति वर्तते। पुनः भवति भो मुनित्रयं नमस्कृत्य। अत्र नमस्कारः विधेयः वर्तते, नमस्कारं करोति श्रीमान् दीक्षित महोदय
नमस्कारं करोति। कं करोति? मुनित्रयं करोति। मुनित्रयम् इत्युक्ते मुनित्रय शब्दस्य अर्थः मया पूर्वमेव उक्तः। मुनिघटितः त्रित्वसंख्या विशिष्ट अवयवघटितः समुदायः। अतः अत्र विशेष्यभूतः कः समुदायः वर्तते, अतः तमेव नमति, नमस्कारं करोति। तर्हि पुनः भवति भो, समुदायस्य नमस्कार कर्मता अस्ति वा, विवक्षिता अस्ति वा? समुदाय को क्या हो रहा? नमस्कार हो रहा। नमस्कार कर्मता समुदाय में जा रही है। अतः समुदाय को नमस्कार कर देने पर भी मुनित्रय जो उसके घटक अवयव हैं, पाणिनि, कात्यायन, पतंजलि, इन तीन मुनियों को तो नमस्कार का लाभ नहीं हुआ। उनको नमस्कार कर्मता कैसे सिद्ध होगी? अपिच प्रीत्याश्रय बोधाश्रय समवायेन कहाँ रहता है? आत्म में रहता, आत्मवृत्ति भवति। समुदाय में थोड़ी रहता है। तो मुनित्रय घटित जो समुदाय है वो थोड़ी बोधाश्रय हो सकता है। तो कहा भैया नहीं, सत्यम वदति वो, यद्यपि नमस्कार कर्मता समुदाय वर्तते, तथापि किं भवति? तत्र समुदायश्च बोधाश्रयः न भवति। तथापि सति विशेषे बाधे विशेषणे अवतिष्ठते, विशेषणे तस्य पर्यवसानं भवति इति धिया। समुदाये तत् बाधश्चेत् विशेषणे तद् घटिकीभूते अवयवे तस्य पर्यवसानं बोध्यम्। अथवा यत् प्रीत्याश्रयत्वं बोधाश्रयत्वम् अवयवे वर्तते तत् समुदाये आरोप्यते चेत् समुदायोऽपि नमस्काराश्रयः भवति, बोधरूपफलाश्रयः भवति, नास्ति काचित् समस्या। अतः अत्र एवं निष्पद्यते यत् किमस्ति मुनित्रयं नमस्कृत्य इत्यत्र मुनित्रय पदे किमस्ति? विचारः, एतावान् विचारः सञ्जातः यत् मुनित्रयं नमस्कृत्य मुनित्रयम् इत्यत्र यद्यपि चतुर्थी, षष्ठी, द्वितीया एतेषां विभक्तीनां प्राप्तिर्वर्तते, किन्तु तत्र द्वितीया विभक्तिरेव भवति, तत्र नापि चतुर्थी भवति नापि षष्ठी विभक्तिः भवति। उपविभक्तेः कार्यविभक्तिरिति न्यायेन न लोकाव्यनिष्ठा खलस्थितीनाम् इति सूत्रेण च निषेधः भवति। तस्मात् तत्र नापि षष्ठी भवति नापि चतुर्थी विभक्तिः भवति, अपि तु मुनित्रयम् इत्यत्र द्वितीया विभक्तिरेव भवति। एवञ्च मुनित्रय पदार्थः कः इत्यपि विचारः सञ्जातः। एवञ्च अत्र एतावान् विचारः सञ्जातः, पुनः श्वः भविष्यति अग्रे तदुक्तिः इति। तदुक्तिः पदे को समासः, कश्च तत्र अर्थः भवति तस्य, एवमेव परिभाव्येति सर्वेपि विचाराः भविष्यन्ति। अतः पुनर्मिलामः श्वः। एतावानेव उक्त्वा अहं विरमामि। सर्वेभ्यो हरि ओम, नमो नमः, नमस्कार, जय श्री।